अथ सुन्दरकाण्डम्। रामाय शाश्वतसुविस्तृतषड्गुणाय सर्वेश्वराय बलवीर्यमहार्णवाय नत्वालिलङ्घयिषुरर्णवमुत्पपात निष्पीड्यतं गिरिवरं पवनस्य सूनुः। चुक्षोभवारिधिरनुप्रययौ च शीघ्रम् यादो गणैः सह तदीयबलाभिकृष्टः। वृक्षाश्च पर्वतगताः पवनेन पूर्वम् क्षिप्तोर्णवे गिरिरुदागमदस्य हेतोः। श्यालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्णवे समरुतोर्वरितात्मपक्षः। हैमो गिरिः पवनजस्य तु विश्रमार्थम् उद्भिद्य वारिधिमवर्धदनेकसानुः। नैवात्र विश्रमणमैच्छदविश्रमोऽसौ निःसीमपौरुषबलस्य कुतः श्रमोऽस्य। आश्लिष्य पर्वतवरं सददर्श गच्छन् देवैस्तु नागजननीं प्रहितां वरेण। जिज्ञासुभिर्निजबलं तव भक्षमेतु यद्यत्त्वमिच्छसि तदित्यमरोदितायाः। हास्यं प्रविश्य सपदि प्रविनिसृतोऽस्मात् देवाननन्दयदुतस्वृतमेषु रक्षन्। दृष्ट्वा सुरप्रणयितां बलमस्य चोग्रम् देवाः प्रतुष्टुवुरमुं सुमनोभिवृष्ट्या। तैरादृतः पुनरसौ वियतैव गच्छन् छायाग्रहं प्रति ददर्श च सिंहकाख्यम्। लङ्कावनाय सकलस्य च निग्रहे स्याः सामर्थ्यमप्रतिहतं प्रददौ विधाता। छायामवाक्षिपदसौ पवनात्मजस्य सोऽस्याः शरीरमनुविश्य बिभेद चाशु। निःसीममात्मबलमित्यनुदर्शयानो हत्वैव तामपि विधातृवराभिगुप्ताम्। लम्बे सलम्बशिखरे निपपातलङ्का प्राकाररूपकगिरावथ सञ्चुकोच। भूत्वा बिडालसमितो निशितां पुरीं च प्राप्स्यन् ददर्श निजरूपवतीं सलङ्काम्। रुद्धो नयाश्वथ विजित्य च तां स्वमुष्टि पिष्टान्तयानुमत एव विवेशलङ्काम्। मार्गमाणो बहिश्चान्तः सोऽशोकवनिकातले ददर्श शिंशुपा वृक्षमूलस्थितरमाकृतिम्। नरलोकविडम्बस्य जानन् रामस्य हृद्गतम् तस्य चेष्टानुसारेण कृत्वा चेष्टाश्च संविदम्। तादृक्चेष्टा समेताया अङ्गुलीयमदात्ततः सीताया यानि चैवासन्नाकृतेस्तानि सर्वशः। भूषणानि द्विधा भूत्वा तान्येवासंस्तथैव च। अथ चूडामणिं दिव्यं दातुं रामाय सा ददौ। यद्यप्येतन्न पश्यन्ति निशाचरगणास्तु ते द्युलोकचारिणः सर्वे पश्यन्त्रिषय एव च। तेषां विडम्बनायैव दैत्यानां वञ्चनाय च पश्यतां कलिमुख्यानां विडम्बोऽयं कृतो भवेत्। कृत्वा कार्यमिदं सर्वं विशङ्कः पवनात्मजः आत्माविष्करणे चित्तं चक्रे मतिमतां वरः। अथ वनमखिलं तद्रावणस्यावलुम्प्य क्षितिरुहमिममेकं वर्जयित्वाशु वीरः। रजनिचरविनाशं काङ्क्षमाणोऽतिवेलम् मुहुरतिरवनादितोरणं चारुरोह। अथाशृणोद्दशाननः कपीन्द्रचेष्टितं परम्
दिदेशकिङ्करान् बहून् कपिर्निगृह्यतामिति समस्तशो विमृत्यवो वराद्धरस्य किङ्कराः समासदन्महाबलं सुरान्तरात्मनोऽङ्गजम् अशीतिकोटियूथपं पुरःसराष्टकायुतम् अनेकहेतिसङ्कुलं कपीन्द्रमावृणोद्बलम् समावृतस्तथायुधैः सताडितश्च तैर्भृशम् चकारतान् समस्तशस्तलप्रहारचूर्णितान् पुनश्च मन्त्रिपुत्रकान् सरावणप्रचोदितान् ममर्दसप्तपर्वतप्रभान्वराभिरक्षितान् बलाग्रगामिनस्तथा शर्ववाक्सु गर्वितान् निहत्य सर्वरक्षसां तृतीयभागमक्षिणोत् अनौपमं हरेर्बलं निशम्य राक्षसाधिपः कुमारमक्षमात्मनः समं सुतं न्ययोजयत् स सर्वलोकसाक्षिणः सुतं शरैर्ववर्षः शितैर्वरास्त्रमन्त्रितैर्न चैनमभ्यचालयत् समण्डमध्यगासुतं समीक्ष्य रावणोपमम् तृतीय एष चांशको बलस्य हीत्यचिन्तयत् निधार्य एव रावणः स राघवाय नान्यथा यदीन्द्रजिन्मया हतो न चास्य शक्तिरीक्ष्यते अतस्तयोः समो मया तृतीय एष हन्यते विचार्य चैव माशुतं पदोः प्रगृह्य पुप्लुवे स चक्रवद्भ्रमातुरं विधाय रावणात्मजम् अपोथयद्धरातले क्षणेन मारुते तनुः विचूर्णिते धरातले निजे सुते स रावणः निशम्य शोकतापितस्तदग्रजं समादिशत् अथेन्द्रजिन्महाशरैर्वरास्त्रसम्प्रयोजितैः ततक्षवानरोत्तमं न चाशकद्विचालने अथास्त्रमुत्तमं विधेर्युयोज सर्वदुस्सहम् स तेन ताडितो हरिर्व्यचिन्तयन्निराकुलः मया वराविलङ्घिता ह्यनेकशः स्वयंभुवः समाननीय एव मे ततोऽत्र मानयाम्यहम् इमे च कुर्युरत्र किं प्रहृष्टरक्षसां गणाः इतिह लक्ष्यमेव मे स रावणश्च दृश्यते इदं समीक्ष्य बद्धवत् स्थितं कपीन्द्रमाशुते बबन्धुरन्यपाशकैर्जगाम चास्त्रमस्य तत् अथ प्रगृह्यतं कपिं समीपमानयंश्च ते निशाचरेश्वरस्य तं सपृष्टवांश्च रावणः कपे कुतोऽसि कस्य वा किमर्थमीदृशं कृतम् इतीरितः स चावदत् प्रणम्य राममीश्वरम् अवैहि दूतमागतं दुरन्तविक्रमस्य माम् रघूत्तमस्य मारुतिं कुलक्षयेतवेश्वरम् न चेत्प्रदास्यसि त्वरन् रघूत्तमप्रियां तदा स पुत्रमित्रबान्धवो विनाशमाशु यास्यसि न रामबाणधारणे क्षमाः सुरेश्वरा अपि विरिञ्च शर्वपूर्वकाः किमुत्वमल्पसारकः प्रकोपितस्य तस्य कः पुरस्थितौ क्षमो भवेत् सुरासुरोरगादिके जगत्यचिन्त्यकर्मणः इतीरिते वधोद्यतं न्यवारयद्विभीषणः स पुच्छदाह कर्मणि न्ययोजयन्निशाचरान् अथास्य वस्त्रसञ्चयैः पिधाय पुच्छमग्नये ददुर्ददाहनास्य तन्मरुत्सखो हुताशनः
ममर्ष सर्वचेष्टितं स रक्षसां निरामयः बलोद्धतश्च कौतुकात् प्रदग्धुमेव तां पुरीं ददाह चाखिलां पुरीं स्वपुच्छगेन वह्निना कृतिस्तु विश्वकर्मणोऽप्यदह्यतास्य तेजसा सुवर्णरत्नकारितां स राक्षसोत्तमैः सह प्रदह्य सर्वतः पुरीं मुदान्वितो जगर्ज च स रावणं सपुत्रकं तृणोपमं विधाय च तयोः प्रपश्यतोः पुरीं विधाय भस्मसाद्ययौ विलङ्घ्य चार्णवं पुनः स्वजातिभिः प्रपूजितः।